गुरुभ्यो नमः। हरः ओम्। गुरुदेवो महादेवो गुरुदेवः सदाशिवः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वज्ञानां दक्षिणामूर्तये नमः। वागर्ताविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। त्रैलोक्यसम्पदालेख्य समुल्लेखनभित्तये सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः। यामाहु सर्वलोकानां प्रकृतिं शास्त्रपारगाः तां धर्मचारिणीं शम्भोः प्रणमामि परां शिवाम्। पञ्चास्य वदनोद्भूतान् पञ्चतत्त्वाधिनायकान् पञ्चब्रह्ममया नौमि पञ्चाचार्यान् जगद्गुरो। आगमार्थं तु देवानां गमनार्थं तु रक्षसाम् कुर्याद्घण्टारवं भक्त्या देवताह्वानलाञ्छनम् इति घण्टानादं कृत्वा ॐ शिव शिव शम्भोराज्ञया प्रवर्तमानस्य आद्यब्रह्मणो द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य पश्चिमप्रदेशे कर्णाटकदेशे व्यावहारिक चान्द्रमानेन शालीवाहनशके प्रभवादि षष्ठी संवत्सराणां मध्ये श्रीमद् विजयनाम संवत्सरे दक्षिणायने ग्रीष्म ऋतौ आषाढमासे शुक्लपक्षे वासरस्तु वासरः शुभवासरयुक्तायां शुभनक्षत्र शुभनामयोग शुभनामकरण एवं गुण विशेषण विशिष्टितायाम् अस्यां शुभपुण्यतिथौ मम उपार्त समस्त दुरितक्षयद्वार श्री पार्वती परमेश्वर प्रीत्यर्थं श्री जगदादि जगद्गुरु रेणुकादि पञ्चाचार्य स्वामिनः प्रीत्यर्थं श्री भ्रमराम्ब समेत श्री मल्लिकार्जुन स्वामिनः देवता प्रीत्यर्थं श्रीमच्छ्रीशैलगिरिराज सूर्यसिंहासनाधीश्वर श्री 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 1008 जगद्गुरु डॉक्टर चन्नसिद्धराम पंडिताराध्य शिवाचार्य महास्वामिनः इष्टलिंग रुद्राभिषेक महापूजा कर्मांगभूत लोककल्याणार्थं विश्वशान्त्यर्थं समस्त सद्भक्तवर्गाणां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्यभाग्यादि महदैश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं नवनवजनित संचित सूचित सकल आगामी आदिभौतिक आदिदैविक आध्यात्मिक त्रिविध तापत्रय निवारणार्थं सकल दुर्दोष निवारणार्थं च सकल इष्टार्थ। सङ्कल्पसिद्ध्यर्थम् अस्माकम् वीरशैव विधान इष्टलिङ्ग भावलिङ्ग आत्मलिङ्ग तनुत्रय शुद्धिपूर्वक अष्टावर्ण षट्स्थल पञ्चाचार्यादि मननपूर्वक श्रीजगद्गुरु पण्डिताराध्य लिङ्गोद्भवमूर्तिनः श्रीमत्श्रीशैलगिरिराज सूर्यसिंहासनाधीश्वर श्री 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 1008 जगद्गुरु डाक्टर् चन्नसिद्धराम पण्डिताराध्य शिवाचार्य महास्वामिनः इष्टलिङ्गरुद्राभिषेक अष्टोत्तर शतनामावलिपूर्वक महामङ्गलारति पूजाम् कृत्वा गुरुलिङ्गजङ्गम पादोदक प्रसाद सिद्ध्यर्थम् श्रीशैल जगद्गुरु पादपूजाम् कर्म करिष्ये इति सङ्कल्प्य। अथ श्री रुद्राध्यायेन महाभिषेकः। अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः एष रुद्रो देवता अग्निक्रतुतरमायामिष्टिकायागम् शतरुद्रीय जपाभिषेकयोर्विनियोगः। सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभस्तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यो श्रीपरमेष्ठी ऋषिः श्रीपरमेश्वर प्रीत्यर्थे शतरुद्रीय जपेऽभिषेके च विनियोगः। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। सर्वक्रत्वात्मने करतलकरपृष्ठाभ्याम् नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरूढपशुबन्धात्मने कवचाय हुम्। ज्योतिष्ठोमात्मने नेत्रत्रयाय वषट्। सर्वक्रत्वात्मने अस्त्राय फट्। ॐ भूर्भुवः सुवरामिति दिग्बन्धः। ध्यानम् आपाताळनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुर ज्योतिस्फाटिकलिङ्गमौळविलस पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकवारमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदम् विप्राभिषञ्चेतिवम् ब्रह्माण्डव्याप्तदेहाभसित इमरुचा भासमाना भुजङ्गैः कण्ठे कालाकपर्धा कलितशशिकलाश्चण्डकोदण्डास्ताः रक्षारुद्राक्षभूषा सुललितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णचिदानन्दम् सदाशिवमहम् भजे। सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो। बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो खगोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। पञ्चब्रह्ममन्त्रेण शुद्धोदकेन स्नापयामि। विश्वात्मने नमस्तुभ्यं शम्भवे सर्वजिष्णवे। रत्नसिंहासनं चारु धरामि शशिशेखर। त्वा दत्तेभिरुद्रशन्तमेभिः शतं हिमा अशेयभेषजेभिः व्यास्मद्वेषो वितरं व्यम्हो व्यमे वाश्चातयस्वाविशोचीः। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। रत्नसिंहासनं समर्पयामि। यद्भक्तिलेशसम्पर्कात् परमानन्दसम्भवः तस्मै ते चरणाब्जाय पाद्यं शुद्धाय कल्पये। श्रेष्ठो जातस्य रुद्रश्रियासि तवस्तमस्तवसा वज्रबाहो पर्षिणः पारमह्मसः। स्वस्ति विश्वा अभीतिरपसो युयोधि। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। पाद्यं समर्पयामि। तापत्रयहरं दिव्यं परमानन्दलक्षणम् तापत्रयविनिर्मुक्तै तवार्घ्यं कल्पयाम्यहम्। मात्वा रुद्रचक्रुधा मा नमोभिर्मा दृष्टुति ऋषभमासहोति। उन्नो वीरामर्पय भेषजेभिः विषक्तमं त्वां भिषजां शृणोमि। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। अर्घ्यं समर्पयामि। वेदानामपि वेदाय देवानां देवतात्मने आचमनं कल्पयामीश शुद्धानां शुद्धिहेतवे। हवेमभिर्हवतेय अविर्भिरवस्तोमेभिर्द्रं निषीय रोदनः स्वमानो अस्यै बभ्रसुशिप्रोरीरधन्मनायै। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। आचमनं समर्पयामि। सर्वकालुष्यहीनाय परिपूर्णसुखात्मने मधुपर्कं महादेव कल्पयामि प्रसीद मे। मधुवातारुतायते मधुक्षरन्ति सिन्धवः माद्वीर्न सन्तोषधीः मधुनक्तमुतोषसो मधुमत्पार्थिवं रजः मधुजौरस्तु नः पिता। मधुमानो वनस्पतिर्मधुमामस्तु सूर्यः माद्भिर्गावो भवन्तु नः। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। मधुपर्कं समर्पयामि। परमानन्दबोधाब्धो निमग्ननिजमूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि प्रसीद मे। उन्माममन्दऋषभो मरुत्वान् प्रक्षीयसा वयसा नाधमानम् गृणेवच्चायामरपाशीया विवासेयम् रुद्रस्य सुम्नम्। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। स्नानं समर्पयामि। अथ मूलमन्त्रेण पाद्यार्घ्याचमनमधुपर्क गन्धाक्षता पुष्पधूपदीप नैवेद्यरूप दशोपचारा भवेयुः। आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। क्षीरेण स्नापयामि। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्म शिवो मे अस्तु सदा शिवो। ईशानमन्त्रेण शुद्धोदकेन स्नापयामि। दधिक्रावणा अकारिशम् जिष्णारश्वस्य वाजिनः सुरभिरामुकाकरप्रण आयोगम् शिदारिषत्। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। दध्ना स्नापयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषमन्त्रेण शुद्धोदकेन स्नापयामि। शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सविता पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। घृतेन स्नापयामि। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। अघोरमन्त्रेण शुद्धोदकेन स्नापयामि। मधुवातारुतायते मधुक्षरन्ति सिन्धवः माद्वीर्न सन्तोषधीः मधुरक्तमुतोषसो मधुमत्पार्थिवम् रजः मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमामस्तु सूर्यः माद्वीर्गावो भवन्तु नः। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। मधुना स्नापयामि। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। वामदेवमन्त्रेण शुद्धोदकेन स्नापयामि। स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां मदाभ्यः। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। शर्करया स्नापयामि। सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः। सद्यो जातमन्त्रेण शुद्धोदकेन स्नापयामि। रकाव्यमुशनेव ब्रुवाणो देवो देवानाम् जनिमा विभक्ति महिरथशुचिबन्धुः पावकः पदावरोहो अभ्येदेवन्। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। कदलीफलरसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। प्रदाश्विने पवमानदीजवा दिव्या अस्रग्रम् पयसा धरीमणि प्रान्तऋषयस्तावीरसुक्षतहेत्वा भुजन्तशिशानवेदसः। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। द्राक्षारसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजावनस्य राजा ऋषा पवित्रे अधिसानो हुवे गृहः सोमो वारुदे सुवान इन्दुः। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। कपित्थरसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। अस्रक्षतः प्रवाजिना गव्या सोमासो अश्वया शुक्रासो वीरयाशवः। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। खर्जूररसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम्। उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात्। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। उर्वारुकरेण स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। प्रजापतेर्वयेतानि पक्ष्माणि यदश्वबाला ऐक्षवीतिरस्ति। यदश्वबालप्रस्तरो भवत्यक्षवेतिरस्ति। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। इक्षुरसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। आपो वा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत्। तस्यान्तर्मनसि कामः समवर्तत। इदकं सृजेयमिति। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। नारिकेलरसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। पवित्रम् ते विततम् ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः। अतप्तनोन्नतामोऽश्नुते श्रुता स यद्वहम् न तत्समाशत। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। आम्लोदकेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। अभ्यञ्जनमभ्यञ्जनाय यथा भागमे वैनान् प्रीणाति। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। सुगन्धतैलेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। अन्नम् ब्रह्मेति विजानात्। अन्नादेव खल्विमानि भूतानि जायन्ते। अन्नेन जातानि जीवन्ते। अन्नम् प्रयन्त विषम् विशन्तीति। शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। परमान्नेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ नमो भगवते रुद्राय। हरः ॐ। नमस्ते रुद्रमन्यवभूतोदयिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यातयिषु शिवतमा शिवम् बभूव ते धनुः। शिवा शरव्या यातवतया नो रुद्रम्। याते रुद्रः शिवा तनो रघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिजागशी। यामिषम् गिरिशम् हस्तेऽभिवर्षस्तवे। शिवाम् गिरित्रताम् कुरु मायिगुंसे पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाश्च वदामसि। यथा नः सर्वमिज्जगदयक्ष्मकम् सुमनासद। अद्य वोचदधिभक्ता प्रथमो दैव्याभिषक। अहेकं च सर्वान् संवयम् सर्वाश्च यातु धान्यः। असव्यस्ताम्रो अरुणमुत बभ्रः सुमङ्गलः। ये क्षेमागुम् रुद्रा अभितो दिक्षु। श्रिता सहस्रशो वैशाखम् मेढयेमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उदैनम् गोपा अदृशन्नदृशन्नुदार्यः। उदैनम् विश्वा भूतानि दृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये हस्य सस्वानोऽहम् तेभ्यो करम् नमः। प्रमुञ्चदन्मनस्त्वमुभयोरात्तियोज्याम्। याश्चते हस्त इषवः पराता भगवो वप। अवतत्यधुनस्त्वगम् सहस्राक्षशतेषु ते। निशीर्यशल्यानामुखा शिवो नः सुमना भव। विज्जम् धनुः कपर्दिनो विशल्यो बाणवागुम् उत। अनेशन्नः शेषव आभुरस्य निषङ्गतिः। या ते हेतिर्मेढष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्मय यक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव तन्वने। परिते तन्वनो हेतिरस्मान् वृणक्त विश्वतः। अतो य इषुतिस्तवारे अस्मन्निदेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हरः ओम्। अग्ना विष्णो सजोषसे मा वर्धन्तु वागिरः धुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीश्च मे क्रतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानः च मे प्राणश्च मे सुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे चक्षुश्च मे बलम् च मभोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। इति प्रथमोऽनुवाकः। प्रथमोऽनुवाकेन षोडशोपचारपूजाम् भवेयुः। ॐ नमो भगवते रुद्राय। हरः ॐ। नमः सोमाय च रुद्राय च नमः ताम्राय च हृणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः स्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च। ॐ इद्भश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृजश्च मे जमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे क्रोधभृश्च माधवनीयश्च मे अग्नीन्द्रश्च मे हविर्धानञ्च मे गृहश्च मे सदश्च मे पुरुषाश्च मे भजदाश्च मे अवभृतश्च मे स्वगाकारश्च मे शिवलिङ्गरूपिणे श्रीसाम्बाय नमः। इत्यष्टमोऽनुवाकः। इत्यष्टमोऽनुवाकेन च षोडशोपचारपूजाम् भवेयुः। ॐ नमो भगवते रुद्राय। हरः ॐ। सहस्राणि सहस्रशो ये रुद्रादिभूम्या एषाकम् सहस्रयोजने वदन्मानि तन्मसे अस्मिन्महन्त्यर्णवे अन्तरिक्षे भवादि एषाकम् सहस्रयोजने वदन्मानि तन्मसे नीलग्रीवाशिकण्ठा शर्वादक्षमाचराः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे नीलग्रीवाशिकण्ठादिवकम् रुद्रा उपश्रिताः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे ये वृक्षेषु सस्पिञ्जरा नीलग्रीवाभिलोहिताः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाकम् सहस्रयोजने वदन्मानि तन्मसे ये पथामतिरक्षैलभृदायव्यतः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे ये तीर्थानि प्रचरन्ति सृगावन्तोनि सङ्गिणः तेषाकम् सहस्रयोजने वदन्मानि तन्मसे। य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे एषागुं सहस्रयोजने वदन्मानि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि मन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीते दशार्धेते दशार्ध्वास्तेभ्यो नमस्ते न मृडयन्तु तेयम् जिष्मा यष्टनो द्वेषितम् वोजम् वेददामि। त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात्। यो रुद्रो अग्नव्यो अप्सु यवोषधीशो यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। एते सहस्रमयुतम् वाचा मृत्योर्मत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय शम्भवे मृत्युर्मे पाहि सदाशिवम्। अपमृत्युर्नश्यताम् आयुर्वर्धताम्। ॐ शान्ति शान्ति शान्तिः। ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च स्वश्च मूर्धा च व्यष्टियश्चान्यायनश्चाण्डश्च भौवनश्च भुवनश्चाधिपतिश्च। शिवलिङ्गरूपिणे श्रीसाम्भाय नमः। इत्येकादशोऽनुवाकः। इत्येकादशोऽनुवाकेन च षोडशोपचारपूजाम् भवेयुः। इडा देवोर्मनर्यग्नने बृहस्पतिरुक्ता मदामि शगंसि विश्वे देवासूक्तवाचः पृथिवीमातर्मामायगुंसे मधुमनिष्य मधुजनिष्य मधुवक्ष्यामि मधुवदिष्यामि मधुमतिम् देवेभ्यो वाचमुद्याशगुंसु श्रेण्या मनुष्येभ्यस्तम् वा देवा अवन्तु शोभायै पितरो वदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुंश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्याभृतम् दिवि त्रिपादोर्ध्वा उदयत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वन्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो हस्यासि राज्यम् ग्रीष्म युग्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तः सविदः कृताः देवा यद्यज्ञम् तन्वानाः। अभद्रम् पुरुषम् वशम् तम् यज्ञम् बर्हिषि प्रोक्षन्न पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञा सर्वहुतः संवृतम् वृषराज्यम् पशोगुम् स्थागुम् शक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुतः ऋतः सामानि जज्ञिरे चन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयागतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यददुः कथिता विकल्पयन् मुखम् किमस्य कौ बाहो कावोरोपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहो राजन्यः कृतः ओरो तदस्य यद्वैश्यः पद्भ्यागम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रेष्णाधौ समवर्तत पद्भ्यामोमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यधास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् रतिरश्रतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एह नाकम् महिमानसजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः संरोधः पृथिव्यैरसाश्च विश्वकर्मण समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते अयनाय प्रजापतिस्तरति गर्भे हन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् वधमिष्टन्ति वेदसः यो देवेभ्य आदपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋतम् ब्राह्मम् जनयन्तः देवाग्रे ददब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ईक्षते लक्ष्मीष्णपत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाण अमम् मनिषाण सर्वम् मनिषाण ॐ तच्छय्यारुणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो हस्त्वद्विपदे शं चतुष्पदे ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। रत्नैकल्पितमासनम् हिमजलैः स्नानम् च दिव्याम्बरम् नानारत्नविभूषितम् मृगमदामोदाङ्कितम् चन्दनम् जाते चम्पकबिल्वपत्ररचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधे पशुपते हृत्कल्पितम् गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोधयुतम् रम्भाफलम् पानकम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलम् मनसा मया विरचितम् भक्षा प्रभो स्वीकुरु। छत्रम् चामरयोरुगम् व्यजनकम् चादर्शकम् निर्मलम् वीणाभेरिमृदङ्गकालः कलागीतम् च नृत्यम् तथा साष्टाङ्गाम् प्रणस्तुतिर्बहुर्विधा हेतः समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजा गृहाण प्रभो। आत्मान्त्वम् गिरिजामते सहचरा प्राणा शरीरगृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तद्धखिलम् शम्भो तवाराधनम्। करचरणकृतम् वा कायजम् कर्मजम् वा श्रवणनयनजम् वा मानसम् अपराधम् विहितमहितम् वा सर्वमेते क्षमेताः। जय जय करुणाब्धे श्रीमहादेव शम्भो महादेव शम्भो महादेव शम्भो। वागर्ताविव सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिविविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ श्रीकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूधनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ वरजुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्गाय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ स्वरमयाय नमः। ॐ परमोत्तये नमः। ॐ अजनेश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञपतये नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्दर्शाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरितन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमदाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्रूपिणे नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ हैर्भुज्ञाय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ पराय नमः। ॐ पूषदन्तभिधे नमः। ॐ अव्यग्राय नमः। ॐ दक्षध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रहृते नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ जगद्गुरो रेणुकाचार्याय नमः। ॐ जगद्गुरो दारुकाचार्याय नमः। ॐ जगद्गुरो एको रामराध्याय नमः। ॐ जगद्गुरो पण्डिताराध्याय नमः। ॐ जगद्गुरो विश्वाराध्याय नमः। साम्बये नमः पार्वतीपतये हर हर महादेव। हर नमः पार्वतीपतये हर हर महादेव। शिव नमः पार्वतीपतये हर हर महादेव। श्रीमज्जगद्गुरो पञ्चाचार्य महाराज की जय। श्रीमज्जगद्गुरो पंडिताराध्य महाराज की जय। श्रीमज्जगद्गुरो डॉक्टर चन्न सिद्धराम पंडिताराध्य शिवाचार्य महाराज की जय। मानव धर्मಕ್ಕೆ ಜಯವಾಗಲಿ, ಮಾನವ ಧರ್ಮಕ್ಕೆ ಜಯವಾಗಲಿ। ಧರ್ಮದಿಂದಲೇ ವಿಶ್ವಕ್ಕೆ ಶಾಂತಿ, ಧರ್ಮದಿಂದಲೇ ವಿಶ್ವಕ್ಕೆ ಶಾಂತಿ। ವಂದೇ ಪಂಡಿತಾರಾಧ್ಯಂ, ವಂದೇ ಪಂಡಿತಾರಾಧ್ಯಂ, ವಂದೇ ಪಂಡಿತಾರಾಧ್ಯಂ। ಸಾಂಬಜೇ ನಮಃ ಪಾರ್ವತೀಪತಯೇ ಹರ ಹರ ಮಹಾದೇವ। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। तत्प्रणमामि सदाशिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गम्। परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। लिङ्गाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। हर शम्भो महादेव विरूपाक्षत्रिलोचन दयासिन्धु दीनबन्धु रक्ष रक्ष महेश्वर। माया समुद्रपतितम् अनन्तकलुषायनम् मामुद्धर महेशान भक्तवत्सल शङ्कर, भक्तवत्सल शङ्कर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर। यत्पूजितं मया देव परिपूर्णं तदस्तु ते, परिपूर्णं तदस्तु ते। ಹಿಂಡನಗಲಿದ ಹಿಡಿಬರದ ಕುಂಜರ ತನ್ನ ವಿಂಧ್ಯವ ನೆನೆವಂತೆ ನೆನೆವೆನಯ್ಯ. ಬಂಧನಕ್ಕೆ ಸಿಲುಕಿದ ಗಿಳಿ ತನ್ನ ಬಂಧುವ ನೆನೆವಂತೆ ನೆನೆವೆನಯ್ಯ. ಕಲ್ದ ನೀನಿತ್ತ ಬಾಯದು ನಿಮ್ಮಂದವ ತೋರಿರಯ್ಯ. ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ, ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ. ಉಸುರಿನ ಪರಿಮಳವಿರಲು ಕುಸುಮದ ಹಂಗೇಕೆ, ಶಮೇ ದಮೇ ಶಾಂತಿ ಸೈರಣೆಗಳಿರಲು ಸಮಾಧಿಯ ಹಂಗೇಕೆ. ಲೋಕವೇ ತಾನಾದ ಬಳಿಕ ಏಕಾಂತದ ಹಂಗೇಕೆ, ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ, ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ. ವಜ್ರದ ಸಂಕೋಲೆಯಾದರೇನು ಪಡರಲ್ಲವೇ, ಮುತ್ತಿನ ಬಲೆಯಾದರೇನು ಬಂಧನವಲ್ಲವೇ. ಚಿನ್ನದ ಕತ್ತಿಯಲ್ಲಿ ಹೊಯ್ದರೆ ಸಾಯದಿರ್ಪರೆ, ಲೋಕದ ಜನರ ಭಜನೆಯ ಭಕ್ತಿಯಲ್ಲಿ ಸಿಲುಕಿದರೆ ಜನನ ಮರಣಗಳಂಜುವವೇ. ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ. ಎರೆಯಂತೆ ಕರಕರಗಿ ಮಳಲಂತೆ ಜರಿ ಜರಿದು ಕನಸಿನಲ್ಲಿ ಕಳವಳಿಸಿ ಆನು ಬೆರಗಾದೆ ಆವಿಗೆಯ ಕಿಚ್ಚಿನತೆ ಸುಳಿ ಸುಳಿದು ನಾ ಬೆಳ್ದೆ ಆಪತ್ತಿಗೆ ಸಖಿಯರನು ನಾನಾರ ಕಾಣೆ ಅರಸಿ ಕಾಣದ ತನುವ ಬೆರಸಿ ಕೂಡದ ಸುಖವ ಕರುಣಿಸ ನೀನೆನಗೆ ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ ಚನ್ನ ಮಲ್ಲಿಕಾರ್ಜುನ ದೇವಾ. त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं पौष्यामि देवेश एकबिल्वं शिवार्पणम्। रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्। उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्।